अखिल शक्तिधर स्वधाम्ना नमस्कार हम अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। शुभम्। कुबेरगुप्तां दिशमुष्णरश्मौ गन्तुं प्रवृत्ते समयं विलङ्घ्य दिग्दक्षिणा गन्धवहं मुखेन व्यलीकनिश्वासमिवोत्ससर्ज। अत्र कथं वा वसन्तः आगतः इति वदति। वसन्तधर्मान् आह कुबेरगुप्तां दिशम्। सूर्यः उष्णरश्मिः सूर्यः कुबेरगुप्तां दिशं गन्तुं प्रवृत्ते। इदानीमेव 5 दिनानि अभवन्। सूर्यः कुबेरगुप्तां दिशं गन्तुं सङ्कल्पं कृतवान्। कुबेरगुप्तां दिशं प्रायशः एतेष्वेव दिनेषु। किञ्चित् एकः स्वादु न भुञ्जीत। कुबेरगुप्तां दिशं दिशि इत्युक्ते उष्णरश्मिः सूर्य उत्तरदिशं गच्छति। किञ्चित् उत्तराभिमुखः गच्छति सूर्यः। कुत्र तिष्ठति इदानीं? दक्षिण सूर्यस्य प्राग्दिशः अत्यंत अधिक दक्षिण प्रान्ते आगच्छति सूर्यः। ततः पुनः उत्तर दिग्भागे प्रविशति। दक्षिणायन पुण्यकाले उत्तरभागे तिष्ठति। ततः दक्षिणदिशि प्रयाणम् आरभते। प्रायशः ईशा आग्नेय दिशि गच्छति इत्यर्थः। दक्षिणायने आग्नेय दिशि गच्छति। आग्नेय दिशः अन्ते तिष्ठति। दक्षिणायन अन्तिमदिने आग्नेय दिशः अन्तिम अग्रभागम् आगच्छति। पुनः तदा उत्तरायण आरम्भं करोति। नाम दक्षिणायन पुण्यकाले उत्तर दिशातः दक्षिण दिशा गमन प्रारंभं करोति सूर्यः। उत्तरायण पुण्यकाले दक्षिण दिशातः उत्तर दिशा गमन आरंभं करोति। एवं ज्ञातं वा? ज्ञातमाचार्य। अत्र आग्नेय दक्षिणातः उत्तर नाम आग्नेय दिशि इति किमर्थम् उक्तवान् इत्युक्ते पूर्णतया दक्षिणां दिशां न गच्छति, न प्राप्नोति सूर्यः। किञ्चित् आग्नेय दिशां गच्छति, किञ्चित् पूर्वदिशा, किञ्चित् दक्षिणदिशा, आग्नेय दिक्पर्यन्तं गच्छति। यदि पूर्णतया दक्षिणां दिशां गच्छति तर्हि दक्षिणदिशि सूर्योदयः भवति। किन्तु संपूर्ण दक्षिणदिशि सूर्योदयः न भवति कदापि। पुनः उत्तरायण पुण्यकाले अपि ईशान्यदिशि गच्छति वा आचार्य? दक्षिणायन पुण्यकाले पुनः जुलै मासे गत्वा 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 किञ्चित् गत्वा किञ्चित् गत्वा किञ्चित् गत्वा ईशान्य दिक्
स्थानं प्राप्नोति। महोदय किञ्चित् ईशान्यं प्राप्नोति दक्षिणायनकाले। दक्षिणायनकाले किं करोति? किञ्चित् आग्नेयतः आरभ्य क्रमेण प्राग्दिशमागत्य तत्र किञ्चित् कालं स्थित्वा पुनः ईशान्यदिशं गच्छति। तावत् पर्यन्तम् महोदय उत्तरायणपुण्यकालः। किञ्चित् सौत् ईस्ट् इति आग्नेय वा महोदय? आग्नेयं, सौत् ईस्ट् आग्नेयं। सौत् ईस्ट् आग्नेयमेव। अग्निः देवता। अग्निः देवता। कुबेरः उत्तरदिक् देवता। अतः किञ्चित् सूर्यः किं करोति? किञ्चित् उत्तरदिशां गच्छति। किञ्चित् उत्तरदिशां इदानीं दक्षिणदिशि अग्रे अस्ति। अग्रे इत्युक्ते पूर्णदक्षिणदिशि न गच्छति सूर्यः। आग्नेयदिक्पर्यन्तं गच्छति, दक्षिणदिशाम् अपि गच्छति, किन्तु पूर्णतया गन्तुं न शक्नोति। सम्पूर्णतया दक्षिणदिशि सूर्यस्य स्थितिर्न भवति, आग्नेयदिक्पर्यन्तमेव भवति। साक्षात् मध्य आग्नेयपर्यन्तं गच्छति, आग्नेय मध्यस्थानं गच्छति, किन्तु दक्षिणमध्यस्थानं न गच्छति। एवमेव उत्तरां दिशं समग्रतया न प्राप्नोति सूर्यः, ईशान्यदिक् पर्यन्तं गच्छति। ईशान्यदिक् मध्यमं गच्छति। अतः पूर्वदिक् स्थिरा भवति। पूर्वदिक् स्थिरा भवति। आगतवान् वा? మీరా ఎవరు? హైదరాబాద్ అంబర్పేట. తిష్ఠు सम्यक् अलङ्कारं करोति। एवम् उष्णरश्मौ सूर्ये उत्तरां कुबेरगुप्तां दिशं कुबेरः उत्तरदिशि तिष्ठति। कुबेर रक्षणं कियत्पर्यन्तं भवति? ईशान्यदिक्पर्यन्तं कुबेराधिकारः भवति। ईशान्यदिशः आरभ्य वायवीयदिक् पर्यन्तं राज्यं भवति कुबेरस्य। सूर्य इन्द्रस्य राज्यं कुत्र भवति? ईशान्यदिशमारभ्य आग्नेयदिक्पर्यन्तं राज्यं तस्य। सूर्यस्य इन्द्रस्य आग्नेयपर्यन्तं नैऋत्य वरकु यमस्य। आग्नेयदिशामारभ्य नैऋत्यदिशापर्यन्तं यमस्य राज्यं। यमस्य वरुणस्य राज्यं पर्यन्तं वायव्यदिशा पर्यन्तं वायवः। वरुणस्य वर्णस्य पश्चिमदिक् वर्णस्य। आचार्य इति। अतः किं भवति? इदानीं दक्षिणदिक् अग्रपर्यन्तम् आगतवान्, शनैः उत्तरं गच्छति सूर्यः। इत्युक्ते ईशान्यपर्यन्तं गच्छति, षण्मासपर्यन्तं किञ्चित् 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 किञ्चित्। यदा वसन्तनवरात्राः भवन्ति तदा साक्षात् प्राग् दिशि तिष्ठति। अतः सर्वदा प्राच्यां सूर्यः न तिष्ठति। वसन्तनवरात्रेषु किञ्चित् इतस्ततः साक्षात् पूर्वस्यां दिशि भवति।
किन्तु तदनन्तरं पुनः वसन्तनवरात्रानन्तरं पुनः उत्तरं गच्छति उत्तरं गच्छति उत्तरं उत्तरं गच्छति गच्छति ईशान्यदिक् गच्छति ईशानपर्यन्तं गच्छति तस्य अधिकारः तावत् अस्ति। इदानीं वयम् एवम् उपविश्य पश्यामः अस्माकम् अहं प्राग्दिशं दृष्ट्वा अहमस्मि मम दृष्टिः भवति एकं यदि अत्र दक्षिणे पश्यामि एवं कर्तव्यं मया उत्तरे पश्यामि एवं कर्तव्यं मया शिरः कम्पनं न कृत्वा पश्यामि इत्युक्ते मम दृष्टिः एवं व्याप्ता भवति ईशान्यपर्यन्तम् आग्नेयदिक् तद्वत् सूर्यस्यापि राज्यं तदेव। अतः किं करोति सूर्यः दक्षिणायने दक्षिणदिक्पर्यन्तं गच्छन् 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 एतावत्पर्यन्तं गच्छति। अत्र दक्षिणम् अस्ति इति कृत्वा मम दक्षिणभागे दक्षिणादिक् अस्ति इति कृत्वा दक्षिणादिशं गच्छन् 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 एवं दृष्टि कोणपर्यन्तं गच्छति। तदनन्तरं पुनः एवं किञ्चित् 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 अद्य किञ्चित् श्वः किञ्चित् परश्वः किञ्चित् एवं रीत्या आगत्य वसन्तनवरात्रेषु साक्षात् भवति। साक्षात् प्राग्दिशि वसन्त नवरात्रि प्रान्ते भवति। एवं पुनः उत्तरायणे जुलै 14-15 पर्यन्तं साक्षात् वामे भवति। आग्नेयकोणे भवति। ईशान्यकोणे तत्तु जुलै 14 किमपि भवति। जुलै 16 तदानीं दक्षिणायनकाले जुलै 16 दिनाङ्के 16 वा 15 वा 14 वा भवति। इदानीमपि तथैव 14 वा 15 वा 16 वा कदाचित् 17 वा भवति। तत्तत् तिथिमनुसृत्य किञ्चित् साधारणतया प्रतिसंवत्सरम् अहं प्रवेश जुलै 16 एव आगच्छति। आम् अतः सूर्यस्य गमनं निश्चितं गमनम् आङ्ग्लमानं कथं भवति इत्युक्ते सौरमर्यादानुसारेण आङ्ग्लमानं भवति। आङ्ग्लेयाः सर्वेपि सौरमानं पुरस्कृत्य कुर्वन्ति। महम्मदीयाः सर्वेपि चान्द्रमानं पुरस्कृत्य कुर्वन्ति। चन्द्रगतिं पुरस्कृत्य। महम्मदीयाः अपि चान्द्रमानं किन्तु ते 12 मासानेव गणयन्ति। वयं किं कुर्मः चान्द्रमान अधिकारिणः एकम् अधिकमासं 13 मासम् अधिकमासं गणयामः। तदा अस्माकं समानकालव्यवस्था भविष्यति। शीतकाले शीतकालः उष्णकाले उष्णकालः। किन्तु महम्मदीयानां तथा न भवति। यदि पूर्वस्थितिः आवश्यकी तर्हि तेषां 32 वर्षाणि वा किं वा भवन्ति। त्रिवर्षाणाम् एकः अधिकमासः खलु तथा 12 अधिकमासाः भवन्ति तर्हि पुनः समानस्थितिं प्राप्नोति। महम्मदीय पञ्चाङ्गे तत्र अधिकमासाः न सन्ति वा आचार्य? न भवन्ति। ते 12 एव गणयन्ति। अत एव अस्मिन् वर्षे उदाहरणतया वदामि अस्मिन् वर्षे जून् मासे रञ्जान् भवति तर्हि आगामिवर्षेण आगामि 3 वर्षेण
चतुर्दशानन्तरं किञ्चित् किञ्चित् परिवर्तते। आगामि वर्षे जून् 15 भवति। पुनः तदनन्तर आगामि वर्षे जून् जुलै मासे भवति रञ्जान्। नाम रञ्जान् इति एकमासं गणयित्वा वदामि। अत एव दीपावली सन्दर्भे रञ्जान् साधारणतया भवति इति वयं चिन्तयामः, किन्तु अस्माकं कार्तिकमासवत् तेषां रञ्जान् मासः, अन्यत् किमपि नास्ति। किन्तु ते अधिकमासं न गणयन्ति इति कृत्वा कार्तिकमासे एकवारं रञ्जान् भवति, मार्गशीर्षमासे एकवारं रञ्जान् भवति, एवं पुष्यमासे एकवारं रञ्जान् भवति, चैत्रमासे एकवारं रञ्जान् भवति। एवम् आङ्ग्लमानानुसारेणापि तेषां किं भवति, आगस्ट् मासे एकवारं रञ्जान् भवति, सेप्टेम्बर् मासे एकवारं। तथा भवति वा आचार्य? तथा भवति वा? आम्, तेषां समानस्थितिः भवेत् इत्युक्ते 12 त्रिगुणित 12 मासाः 36 वर्षाणि भवन्ति। पुनः अस्माकं मासाः तेषां मासाः समानाः भवेयुस्तर्हि अधिकमासाः पुनः भवेयुः। अधिकमासाः 12 कदा भवन्ति? अधिकमासाः वर्षत्रयस्य एकवारं। वर्षत्रयस्य एकम्। अतः वर्षत्रयपर्यन्तं सा रञ्जान् समानं भवति, पुनः वर्षत्रये एकवारं रञ्जान् भिन्नं भवति। एकवारं ग्रीष्मकाले रञ्जान् भवति, एकवारं अहं ज्येष्ठमासे। कदापि तत् एवं दृष्ट्या न दृष्टवती पूर्वं महोदय। इदानीं परिशीलयतु, ज्ञायते। पूर्वपञ्चाङ्गान् परिशीलयन्तु, ज्ञायन्ते। मम सन्ति कति बहवः स्नेहिताः सन्ति महोदय। तर्हि पश्यतु। महोदयः सन्ति वा तस्मिन्? आमां, मम स्कूल् बालक पाठशाला मध्ये सन्ति। किन्तु कदापि एवं दृष्ट्या न परिशीलितवती। अहं न डिसेम्बर् मासे नवेम्बर् मासे कदापि न श्रुतवान् रञ्जान् मासं सर्वदा। इदानीं कुबेरगुप्तां दिशम् उष्णरश्मौ गन्तुं प्रवृत्ते समयं विलङ्घ्य दिग्दक्षिणा गन्धवहं मुखेन व्यलीकनिश्वासमिव उत्ससर्ज। एतावता सूर्यस्य गमनं सम्यक् ज्ञातवन्तः। अद्य ज्योतिषिकाः जानन्ति एतद्विषयम्। अहमपि बहुकालानन्तरं ज्ञातवान्। वयमपि इदानीं कुबेरगुप्तां दिशम् उत्तरदिशम् उष्णरश्मौ गन्तुं प्रवृत्ते सति। गन्तुं प्रवृत्तः इत्युक्ते सङ्क्रान्तिः इत्यर्थः। यदा सङ्क्रान्तिः जाता तदा समयं विलङ्घ्य दक्षिणादिक् गन्धवहं मुखेन व्यलीकनिश्वासमिव उत्ससर्ज। दक्षिणादिक् किं करोति तदानीं? वायुं मया सूर्यः इदानीं गन्तुं प्रवृत्तः। कथम् अहं जीवामि, कथं जीवामि इति चिन्तयति। वायुः चिन्तयति। अत एव
व्यलीकनिश्वासमिव उत्ससर्ज। तस्य उपरि प्रेम अस्ति इव तत्प्रेम अनुसारेण अस्ति इव प्रकटनं करोति। अम्मा सूर्यः गच्छति वा सूर्यः गच्छति वा इति बाधां प्रकटयति। वायुः वा आचार्य? सा वायुः बाधा बाधा एव प्रकटयति वा? शीतलवायुरूपेण बहिरागच्छति। सूर्यः ज्ञातं वा? वायुः सर्वत्र तिष्ठति खलु आचार्य? गन्तुं प्रवृत्ते श्रूयते वा? भवन्तं श्रूयते वा आचार्य? वायुः सर्वत्र तिष्ठति खलु आचार्य? न श्रूयते वा? श्रूयते महोदय। श्रूयते आचार्य। भवतु एकक्षणं पुनः आगच्छामि। मया न श्रूयते। आहा, एवं वा, अस्तु। నాకు ఇది సరిగ్గా అర్థం కాలేదండి. ఈ గమనం ఏం చెప్తున్నారో. అంటే కొంచెం అంటే డైరెక్షన్స్ అర్థమవుతున్నాయి గానీ ఉత్తరాయణం నుంచి దక్షిణాయనంకి వస్తున్నప్పుడు అదే పూర్తిగా ఆగ్నేయ సౌత్ ఈస్ట్ కార్నర్ నుంచి నార్త్ ఈస్ట్ కార్నర్ కి మూవ్ అవుతుంటాడు సూర్యుడు. మళ్ళీ దక్షిణాయనం నుంచి ఉత్తరానికి మళ్ళీ కిందకు వస్తుంటాడు. సో కరెక్ట్ గా ఉగాది టైంలో మధ్యలోకి వస్తారు, తూర్పు. కరెక్ట్ గా తూర్పు మధ్యలోకి వస్తారు తూర్పుకి. అది ఓకే. అది ఇప్పుడు ఆచార్య ఇదాनीं श्रूयते वा आचार्य? सुष्ठु श्रूयते। इदानीं वायुः सर्वत्र तिष्ठति खलु, वायुः किमर्थं बाधां प्राप्नोति आचार्य? वायुः न प्राप्नोति, दक्षिणादिक् दिक्केव दक्षिणदिक्केव बाधा प्राप्नोति। सूर्यः नास्ति इति। इदानीम् अवगतं, सूर्यः नास्ति इति। दक्षिणदिक् निःश्वासं वास्तव प्रेम न सूर्य उपरि, केवलं नाटकप्रेम वा? व्यलीकनिश्वासमिव कपटनिश्वासमिव इति अत्र वदति। गन्धवहं मुखेन उत्ससर्ज इत्युक्ते तत्र किञ्चित् रहस्यं किमित्युक्ते शैत्यमेव भवति, उष्णं न भवति। सूर्यः नास्ति खलु? इदानीं सूर्यः उत्तरायणं प्रविष्टः इत्युक्ते सद्यः आतपः भवति वा? न भवति। किञ्चित् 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 शनैः भवति। तत् शनैः यदा भवति दक्षिणदिक्तः पूर्वदिक् गच्छति किञ्चित्, तस्मिन् समये दक्षिणदिक् निश्वासः किञ्चित् शीतलं भवति, क्रमेण तत् उष्णं भवति अन्ते। उत्तरदिक् उत्तर अदे नार्त्। अवगतम् आचार्य? व्याख्यानं पठामः वा आचार्य? पठन्तु। कुबेर इति उष्णरश्मौ सूर्ये साहसिके च नायके समयं दक्षिणायन सूर्यं नायकमित्यपि वर्णयति अत्र। दक्षिणादिक् नायिका। समयं दक्षिणायनकालं संगमकालं च विलङ्घ्य च अकाण्डे व्यतिक्रम्य इत्युक्ते किम् आचार्य? अकाण्डे व्यतिक्रम्य इत्युक्ते संगमकालः नायकः किं करोति? संगमार्थम् आगच्छति दक्षिणादिक् नायिकाम्, किन्तु विलम्बेन आगतः।
सूर्यः। हम्म। विलम्बेन किमर्थम् आगच्छति? सप्तवादनपर्यन्तमपि इदानीं सूर्योदयः न भवति। अतः दक्षिणादिशः दुःखं भवति वा न भवति वा, मम समीपे सूर्यः नागच्छति इति। दुःखं भवति आचार्य। अधिककालं सूर्यः नास्ति इति दुःखं भवति। अतः शनैः उत्तरदिशं गच्छति सूर्यः। तदा किं भवति? पुनः षड्वादनपर्यन्तं गच्छति। इदानीं 10:07 सूर्यः आगच्छति। इदानीम् आगच्छति, अनन्तरं पादोन-सप्तवादने, अनन्तरं एवं रीत्या पादोन षड्वादने न, पादोन सप्तवादने, तदनन्तरं 20:07 तदनन्तरं एवमेवं न्यूनं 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 कृत्वा अन्ते षड्वादने भवति सूर्यः। अतः दक्षिणादिशः मया प्रथमम् इदानीं सद्यः न गच्छति सूर्यः। सद्यः साक्षात् षड्वादनपर्यन्तं न गच्छति। अमेरिकायां तु साक्षात् 1 घण्टा पूर्वं 1 घण्टा परं भवति। तेपि समयं न जानन्ति इति कृत्वा, तेपि समयज्ञानं न प्राप्नुवन्ति। भारतीयाः एके एव समयज्ञानं प्राप्नुवन्ति। अतः अमेरिकायां किं भवति? स्थानभेदेन भिन्न भिन्न समयानि, भिन्न भिन्न परिवर्तनानि क्रियन्ते तैः। तद् अनावश्यकम् वस्तुतः अनावश्यकम् आचार्य। डेलैट् सेविङ्ग् आवश्यकम् इति इदानीमपि के वदन्ति, किन्तु अस्माकं किञ्चित् रात्रिर्भवति, केषाञ्चन सन्ध्या भवति, केषाञ्चन सायङ्कालः भवति। भवतु नाम, स्थानभेदेन भवति, समयः एक एव भवतु। लङ्घ्य अकाण्डे व्यतिक्रम्य। अतः इदानीं समयं विलङ्घ्य आगच्छति वा न वा सूर्यः? आगच्छति। षड्वादने आगन्तव्यं, 10:07 आगतः। विलम्बेन आगतः। अतः दक्षिणादिक् मुखेन व्यलीकनिश्वासमिव उत्ससर्ज। व्यलीकन्नाम प्रणयकोपः, कपटकोपं दर्शयति। कोपं दर्शयति इति कृत्वा पुनः सूर्यः दक्षिणादिशः क्रमेण उत्तरां दिशं गच्छति। तदा उत्तरादिशः पुनः कोपः भवति। सा एका नायिका। अतः तामपि त्यक्त्वा पुनः दक्षिणादिशम् आगच्छति। सूर्यः आगच्छति इति कोपः दर्शयति वा महोदय? विलम्बेन आगच्छति इति। विलम्बेन इदानीं विलम्बेन सूर्यस्य उदयः भवति खलु वत्से? आमां, विलम्बेन एव भवति। भवतामपि विलम्बेन भवति खलु? किन्तु वयं समयः परिवर्तनं कृतवन्तः, विलम्बेन भवति इति। अत एव अस्माकम् इदानीं 6:00 एव भवति। 6 किञ्चित् प्रतिदिनं परिवर्त्य पश्यतु समयं। प्रतिदिनं न परिवर्त्य हठात् परिवर्तते वा घण्टा? आं महोदय। न भवति।
प्रतिदिनं समयभेदः कर्तव्यः। प्रतिदिनं कर्तव्यः। सप्तवादने भवति महोदय, सप्तवादने एव सूर्योदयः। प्रतिदिनं सूर्यस्य गमनं प्रतिदिनं भवति वा न भवति वा वत्से? गमनं भवति महोदय। प्रतिदिनं परिवर्तनम् अस्ति वा नास्ति वा वत्से? किञ्चित् किञ्चित् अस्ति एव। अतः सोढ्वा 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 स एव समयः इति सोढ्वा सोढ्वा हठात् घण्टां परिवर्तयन्ति भवदीयाः। तदेव सहनं भवति तर्हि किं भवति? किमपि न भवति। आं महोदय, तदपि एकः विषयः अस्ति महोदय, एतत् समयपरिवर्तनं न कुर्मः इति अपि एकः विषयः विचारः अस्ति। विचारः आगत, आम्, अमेरिकादेशे अपि। चेत् सौकर्यं भवति, जनानां व्यवहारे सौकर्यं भवति। पुनः भवतां समयः कः, मम समयः कः, केषां समयः कः इति नित्यं चिन्ता। नित्यं चिन्ता, आम्। अयोध्यां प्रति गत्वा आगम्यता ఉభయమపి మరి మీరు అనుకుంటే మేము కూడా కుంభమేళ పారాయణం. మళ్ళీ రేపు వస్తారా? బుధవారం రోజు రాత్రి వరకు వీళ్ళంతా పెడుతున్నారు, వీళ్ళందరూ. అబ్బా, అయితే సరే, శుభం భవతు. మిళిత్వాగమనం మిళిత్వాగమనం. అలాగే అంటే వీళ్ళంతా ఇక్కడే ఉంటారేమో అనుకున్నాను నేను అమాయకంగా. భవతు వెళ్ళిక నిశ్వాసం. మరి మనం ఎప్పుడు వెళ్ళాలి? प्रतिदिनं भवतु, वदतु सूर्यपरिवर्तनं वत्स। किञ्चित् किञ्चित् भविष्यति, किन्तु अमेरिकादेशे हठात् एकघण्टा परिवर्तनं कुर्वन्ति। एतत् न तत् कथमस्ति इत्युक्ते, तत् कथमस्ति इत्युक्ते बालकः प्रथमदिने यथा अस्ति द्वितीयदिने तथैव अस्ति, तृतीयदिने यथा अस्ति चतुर्थदिने एव अस्ति, एवं संवत्सरानन्तरं ठक् इति वृद्धिं प्राप्तवान् एव अस्ति। सम्यक् उपमानं दत्तवान् आचार्य भवान्। प्रतिदिनं वृद्धिं न कृत्वा हठात् महावृद्धिं प्राप्नोति वा? कमर्थस्य घण्टा परिवर्तनम् आगतमाचार्य विलङ्घ्य अकाण्डे व्यतिक्रम्य कुबेरगुप्तां धनपतिपालितां कुत्सितशरीरेण केनचित् रक्षितां च दिशम् उदीची स्त्रीलिङ्ग. कुत्सितशरीरम् इत्युक्ते दक्षिणायने दक्षिणभागे यदा सूर्यः भवति तदा संकुचितं शरीरं भवति। दक्षिणादिशायां यथा भवति अस्माकं शरीरं कुत्सितं भवति। कुत्सितं भवति, सूर्यः नास्ति शैत्ये। कुत्सितशरीरेण केनचित् रक्षितां च दिशम् उदीची स्त्रीलिङ्गक्षिप्तां काञ्चिन् नायिका च। उदीची दिशा एव नायिका इति स्त्रीलिङ्गम्। दिशम् उदीची गन्तुं चलितुं साङ्गन्तुं च प्रवृत्ते सति दक्षिणा नाम सूर्यः उत्तरां दिशं त्यक्त्वा शनैः कुञ्चितः भवति, अल्पः अल्पः भवति सूर्यः। दक्षिणादिक् नायिका,
दक्षिणादिक्नायिकायाः गृहं कथमागच्छति सूर्यः? किं चिन्तयति वा? गच्छामि वा गच्छामि वा न वा इति चिन्तनं कुर्वन्निव गच्छति सः। अन्ते अतीव नम्रभावेन विनम्रभावेन गच्छति। कुत्सितं भूत्वा। एतत् सर्वं भावना, कल्पना। रघु कालिदासस्य भावना सूर्य దిక్కు నాయిక ఏంటి, వెళ్ళడం ఏంటి, రావడం ఏంటి, అంతా కాళిదాసు కవి హృదయం. ఏదో పూర్తిగా ఏం వెళ్ళిపోద్దు దక్షిణ దిక్కు, మళ్ళీ కొంచెం దానికోసం ఎంత కల్పన అసలు. అసలు కథ చిన్నదే ఉంటుంది కానీ ఎంత వివరణ. అవును. వ్యలీక నిశ్వాస వివా. श्रूयते वा? श्रूयते आचार्य? वदतु इदानीं। गन्तुं चलितुं सङ्गन्तुं च प्रवृत्ते सति दक्षिणादिक् दक्षिण्यवती नायिका च मुखेन अग्रभागेन वक्त्रेण च वहति इति वहः। पचाद्यच् गन्धवहम् अनिलं व्यलीकेन दुःखेन निःश्वासस्तं व्यलीकनिश्वासमिव दुःखे वैलक्ष्ये व्यलीकम् अप्रियं प्रिय अकार्यवस्तुनोः इति वैजयन्ती। व्यलीकमप्रिय अकार्यवस्तुनोः इति वैजयन्ती कोशः। उत्ससर्ज प्रवर्तयामास स्वभर्तरि समयोल्लङ्घ्येन पराङ्गनासङ्गति प्रवृत्ते सति स्त्रियो दाक्षिण्यादिकञ्चित् वद दुःखं निश्वसन्ति इति भावः। दुःखं निश्वसन्ति इति भावः। अकिञ्चिद्वदाः किमपि न वदन्तः दुःखात् निश्वसन्ति। स्त्रियः किं कुर्वन्ति? प्रियः भर्ता परस्त्री संगमं कृत्वा आगच्छति तर्हि सद्यः एव कुत्र गतवान् किमर्थमिति युद्धं न कुर्वन्ति। पतिव्रताः स्त्रियः किं कुर्वन्ति? बहिर्न वदन्ति। उच्यते तर्हि भर्तृ तिरस्कारो भवति, भर्तुः कोपो भवति इति मत्वा अन्तरेव इत्येवं मुखं पिधाय निश्वासं स्वीकुर्वन्ति। मम कर्म एवमस्ति, मम कर्म एवमस्ति इति चिन्तनं कुर्वन्ति। ज्ञातं वा? ज्ञातम् आचार्य। మీరు చదువుతారండి ఇక్కడి నుంచి? చాలా పెద్దది ఉంది కదా మీకు. उत्तरायणे सति मलयानिलाः प्रवृत्ता इति वाक्यार्थः। मलयानिल महोदय अनिलाः वा? मलय अनिलाः प्रवृत्ता इति वाक्यार्थः। अत्र उत्प्रेक्षालङ्कारः। उत्तरायणे सति मलय अनिलाः प्रवृत्ता इति वाक्यार्थः। न च समास उक्ति समासोक्तिरलङ्कारः भवतु इति केचन उक्तवन्तः।
उक्तिः उक्तिरेव यमुत्प्रे इयं न च समास उक्तिरेव उक्तिरेवयम् समास उत्प्रेक्षानुप्रविष्टेति उत्प्रेक्ष अनुप्रविष्टेति शङ्कितव्यम् एतत् समासोक्ति अलङ्कार एव उत्प्रेक्ष अनुप्रविष्ट उत्प्रेक्षया सह समासोक्ति अलङ्कार एव इति वदति कश्चन तथा न वक्तव्यमिति वदति केवल विशेषण सामर्थ्यादेव अप्रस्तुत प्रतीतौ सा उत्तिष्ठते केवल विशेषण सामर्थ्यादेव अप्रस्तुत प्रतीतिर्भवति चेत् सा उत्तिष्ठते अत्र तु दक्षिणेति विशेष्य सामर्थ्यात् अपि विशेष्य सामर्थ्यादपि नायिका प्रतीयते अतः अप्रस्तुत प्रतीतिः स्पष्टतया प्रकाशते इति कृत्वा अत्र उत्प्रेक्षा एव समासोक्तिः नास्ति इति समासोक्तिः परिस्फूर्तिः प्रस्तुते अप्रस्तुतस्य चेत् इति प्रस्तुते अप्रस्तुतस्य प्रतीतिः चेत् समासोक्तिरलङ्कारः श्लेष एव प्रकृति प्रकृता प्रकृति विषयः उभयश्लेषे श्लिष्ट विशेष्यान् अंगीकारात् एष एव अलङ्कारः उच्यतामिति पुनः वक्ष्यामि चैव प्रकृता प्रकृति विषयः उभयश्लेषे तस्मात् एतत् सर्वं किञ्चित् व्याकरणम् एव अलङ्कारविषये एव अलङ्कारविषये तस्मात् शब्दशक्तिमूलोऽयं ध्वनिः मूलः अयं ध्वनिः शब्दशक्तिमूलः अयं ध्वनिः स च व्यलीकीनः व्यलीकनिश्वास रूप श्वासरूप निश्वास व्यलीकनिश्वासरूप व्यलीकनिश्वासरूप चेतनधर्म संभावनार्थं दक्षिणस्य दिशो नायिका दक्षिणस्य दिशः नायिका सह अभेदमासात् साधयन् अयन्नभेदलक्षण अतिशयोक्ति उपजीविनीम् निश्वासमेव इति वाच्योत्प्रेक्षां निर्वहति इति వాచ్యసిద్ధ్యాయ భూత ఇది మనకు చదువుకోవడానికే సరిపోతుంది పెద్దగా ఉన్నాయి కదండి అబ్బో ఇత్యుత్పశ్యామః కుమార్ సంభవంలో నేను చూస్తున్నాను వ్యాఖ్యానం చదవడానికి కూడా టైం పడుతుంది మన రఘువంశంలో కొంచెం చదవగలిసాము కొంచెం సరళంగా ఉంది కానీ ఇందులో ఫస్ట్ నుంచి అలానే ఉంటుంది ఎక్కడికక్కడ అసలు నాకు అంటే సగమే అర్థమైంది ఇప్పుడు అవును ఈ విషయాలు అయితే అంతేలేండి ఇంకా అవును ఈ శ్లేష అలంకారం ప్రస్తుత అప్రస్తుత మేబీ శ్లోకం చెప్తున్నప్పుడు మహోదయకి కొంచెం అలంకారాల గురించి చెప్పమని చెప్పాలేమో ఎన్ని రకాలు ఉంటాయి అంటే మేబీ అంటే కొంచెం మనకి ఇప్పుడు కాళిదాసు చదువుతున్న పుస్తకాలన్నీ కూడా మనకి వ్యాకరణం మీద చిన్న పట్టు వస్తూ రావడానికి కదా
అవునండి. అవును. చిన్నగా కొంచెం సందులు డిస్క్రిప్షన్ గాని, లేదా అలంకారాలు ముఖ్యంగా. సందులంటే సరే కొంచెం పర్వాలేదు బేసిక్ తెలుసు వరకు మనకి. అవును. బేసిక్ వరకు కొంచెం అలంకారాలు కూడా చెప్తే ఆ శ్లోకంలోనే పట్టుకోవడము అలా కొంచెం కూడా మనం కొంచెం చేస్తే అర్థమవుతుందండి. ఎక్సర్‌సైజ్‌లు అవుతుంది. వ్యాకరణంలో కూడా మనకి అవునండి. అవును. ఇప్పుడు మనం ఆ భాగం మొత్తం వదిలేస్తున్నాం. ఆ! అయ్యో! ఇది అర్థం కావట్లేదులే వ్యాకరణ విశేషాలే అని ఊరుకుంటున్నాం. అది చిన్నగా నేర్చుకోవచ్చేమో అడిగి. అవును. ఒక స్టెప్పు కొంచెం ముందరకెళ్తాం అప్పుడు మనకి కొంచెం. యాహ్! ఇంట్రెస్ట్ కొంచెం యాహ్! మహోదయ వస్తారండి ఇంకా ఇప్పుడు మనకి. ఇంక పడుకోవాలండి. యాహ్! 10:50 అయిపోయిందండి. మేబీ ఒక్క 3 నిమిషాలు చూసి ఇంకా ఫోన్ చేస్తాను 10:50. అలాగేనండి. యాహ్!